परमेश्वर्यै नमः मूल प्रकृत्यै नमः अव्यक्तायै नमः अव्यक्ताव्यक्त स्वरूपिण्यै नमः प्राकृत्यै नमः विविधाकारायै नमः विद्या शिवपरायै नमः शिष्टशिष्टायै नमः शिष्टपूजितायै नमः अप्रमेयायै नमः स्वप्रकाशायै नमः मनोवाच गोचरायै नमः चित्तै नमः चेतनारूपायै नमः जगसत्यै नमः विरात्मिकायै नमः कायत्यै नमः व्याधित्यै नमः चन्द्रायै नमः द्विजरूपशोभिता तेजोवत्यै नमः प्रियनयनायै नमः लक्षितामरूपिण्यै नमः नालिन्यै नमः हंसयै नमः मात्रे नमः कल्याचलवासिन्यै नमः रुद्राय नमः उनकी माता ने आए ఐదు బియ్యపిండి దీపాలు 5 జ్యోతులు నెయ్యితో తీసుకొచ్చి అమ్మవారికి